అందరికీ నమస్కారం అండి శ్రీ గణేశాయ నమ శ్రీ సరస్వతి శ్రీ గురుభ్యో నమ ఈరోజు ఆది శంకరాచార్యుల వారి జయంతి సందర్భంగా శివానంద లహరిలోని శ్లోకాలని అలాగే అర్థాన్ని కూడా తెలుసుకుందాం నాలుగవ శ్లోకం సహస్రం జగతి సహస్రే క్షుద్రఫలదా न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीना निकटभाजाम सुलभं चिरं याचे शम्भो शिव तव पदाम्भोजभजनम् सहस्रं ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीना निकटभाजाम सुलभं चिरं याचे शम्भो शिव तव पदाम्भोजभजनम् सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीना मपिनिकटभाजामसुलभं सुलभं चिरं याचे शम्भो శివ తవ పదాం భోజ భజనం దీనికి అర్థం ఎలా ఉన్నదండి అల్పమైన ఫలాలను ప్రసాదించే దేవతలు ఈ జగత్తులో వేల కొలది ఉన్నారు వారిచ్చే ఫలాలను గురించి కానీ వారిని గురించి కానీ కలలో కూడా తలచను మంగళస్వరూపుడైన ఓ దేవా సమీపంలో ఉన్న బ్రహ్మాదులకు కూడా లభించని నీ పాద పద్మముల సేవనే ఎల్లవేళలా నేను యాచిస్తున్నాను అనేది ఈ దీని యొక్క అర్థం ఇంకొకసారి నాలుగో శ్లోకం సహస్రం జగతి నమన్యే స్వప్నేవా तदनुसरणं तत्कृतफलं हरिब्रह्मादीना निकटभाजाम सुलभं चिरं याचे शम्भो शिव तव ऐदो श्लोकम् स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथितकृपया पालय विभो स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञा प्रदितकृपया पालय विभो स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते పశు మాం సర్వజ్ఞ ప్రధిత విభో ఇప్పుడు దీని అర్థాన్ని తెలుసుకున్నామండి సర్వేశ్వర స్మృతులందు స్మృతులందుగాని తర్క వ్యాకరణాది శాస్త్రములందు కానీ వైద్యమునందు కానీ జ్యోతిష్యమునందు కానీ కవిత్వమునందు కానీ సంగీతమునందు కానీ పురాణములు చెప్పుటలో కానీ నాట్యంలో కానీ హాస్యం చేత నవ్వించుటలో గాని నేను నేర్పు లేనివాడను ఇలాంటి వాని మీద రాజులకు ప్రీతి ఎలా కలుగుతుంది కనుక వేదవేద్య ఏమీ ఎరుగని పశువునైనా నన్ను పశుపతివైన నీవే దయతో రక్షించాలి అనేది ఈ శ్లోకం యొక్క అర్థం ऐदौ श्लोकं इोक्सार स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञा प्रधितकृपया पालय विभो स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते పశు మాం సర్వ్ఞా ప్రధితృపయా పాలయ విభో ఇప్పుడు నాలుగు ఐదు శ్లోకాలు కలిపి చదువుదాం సహస్రం వర్తం తే జగతి విబుదా క్షుద్రఫలదా నమన్యే స్వప్నే तदनुसरणं तत्कृतफलं हरिब्रह्मादीनामपि निकटभाजाम सुलभं चिरं याचे शम्भो शिव तव सहस्रं वर्तं ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीनामपि निकटभाजाम चिरं याचे शम्भो शिव तव पदाम्भोजभजनम् स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रदितकृपया पालय विभो स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथित पालय विभो स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथितकृपया पालय विभो स्मृतौ शास्त्रे वैद्ये शकुनकवितागानपणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रदितकृपया पालय विभो नालको श्लोकं सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीना निकटभाजाम सुलभम् चिरं याचेशं भो शिव शिव तव सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीना निकटभाजाम सुलभं चिरं याचेशम्भो शिव तव पदाम्भोजभजनम् सहस्रं वर्तं ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीनामपि निकटभाजाम सुलभं चिरं याचेशं भो शिव तव पदाम्बोजभजनम् स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा चतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते పశు మాం సర్వజ్ఞ ప్రధిత కృపయా పాలయ విభో ఇప్పుడు మొదటి శ్లోకం నుంచి ఒకసారి ఐదు వరకు ఐదో శ్లోకం వరకు చదువుదాం శివానందలహరి మొదటి శ్లోకం కళాభ్యాం చూడాలంకృత శశికాభ్యాం నిజ తపహ फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तो कर्तृभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्फुरदनुभवाभ्यां नतिरियम् कलाभ्यां चूडालङ्कृतशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोकत्रिभुवनशिवाभ्यां हृदि पुनः वाभ्यामानन्दस्फुरदनुभवाभ्यां नतिरियम् रेण श्लोकं गळन्ती शम्भो त्व चरितसरितः किल्बिषरजो दळन्ती धीकुल्या सरणिषु पतन्ती विजयताम् दिशन्ति संसारभ्रमणपरितापोपशमनं वसन्ती मच्चेतो ह्रदभुवि शिवानन्दलहरी गळन्ती शम्भो त्वचरितसरितः दलन्ती धीकुल्या सरणिषु पतन्ती विजयतां दिशन्ती संसारभ्रमणपरितापोपशमनं वसन्ती मच्चेतो ह्रदभुवि शिवानन्दलहरी मूढो श्लोकं त्रयी वेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवन् देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बम् शिवमतिविडम्बं हृदि भजे नागो श्लोकं सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीनामपि निकटभाजाम चिरं याचे शम्भो शिव तव पदाम्भोजभजनम् सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीन నేకట భాజ మసులభం చిరం యాచే శంభో శివ తవ పదాం భజనం ఇప్పుడు ఐదో శ్లోకం చివరది ఈ రోజుకి ఐదో శ్లోకం చివరది స్మృతౌ శాస్త్రే వైద్యే శకున కున గాన ఫణితౌ పురాణే स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथितकृपया पालय विभो स्मृतौ शास्त्रे वैद्ये फणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथितकृपया पालय विभो జై శ్రీరామ్ జయ శ్రీకృష్ణ ధన్యవాదాలండి శ్రీమాత్రే నమ శివానందలహరి ఐదు శ్లోకాలు పూర్తయ్యాయి ఇప్పుడు ఓం నమ శివాయ